विप्रपूज्यं विश्ववन्द्यं विष्णु शंभो प्रियं श्रिदं विप्रप्रदासारं निरतं साकारां प्रणमाम्यहम् मत्तमालङ्गगमनं कारुण्यमामृतपूजितं सर्वविघ्नहरं देवं साकारां प्रणमाम्यहम् अस्मत्कुलेश्वरं देवं अस्मत्शत्रुविनाशनम् अस्मदिष्टप्रदासारं साकारां प्रणमाम्यहम् पाण्डेसवंशतिलकं केरळे केलिविग्रहम् आत्रत्राणवरं देवं साकारां प्रणमाम्यहम् शिववीर्य समुत्पूत श्रीनिवास तानुपव सखिवागनुजं वन्दे साकारां प्रणमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते श्रीभूतनाथ सदानंद सर्वभूत दयापर रक्ष रक्ष महाबाहे शास्त्रे तुभ्यं नमो नमः।